नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे 17 पाठः, मार्च मासस्य 14 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। धात्वर्थप्रकरणस्य अष्टमी कारिका अस्माभिः अधीयमाना अस्ति। एतावता किं किम् अधीतम् इति संक्षेपेण पश्यामः। प्रथमकारिकायां भट्टोजीदीक्षितैः मङ्गलाचरणपूर्वकं ग्रन्थस्य उद्देश्यं कथितं। फणिभाषितभाष्याब्धेः शब्दकौस्तुभोद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते। अनेन महाभाष्ये विमृष्टानां विचाराणां शब्दकौस्तुभे च विस्तरेण प्रतिपादितानां वैयाकरणसिद्धान्तानां संक्षेपेण कथनम् अस्य ग्रन्थस्य नाम वैयाकरणमतोन्मज्जनकारिकायाः उद्देश्यम् इति ज्ञातम्। तस्य वैयाकरणमज्जनसारस्य व्याख्यारूपः अयं ग्रन्थः वैयाकरणभूषणसारः, यत्र कारिकाणां व्याख्यानं क्रियते। फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति द्वितीया कारिका। धात्वर्थप्रकरणस्य प्रमुखः सिद्धान्तः अनया कारिकया उक्तः। धातुः फलस्य व्यापारस्य च वाचकः, अर्थात् फलव्यापारौ धात्वर्थः, कर्तृकर्मणि तिङर्थः, व्यापारमुख्यविशेष्यकशाब्दबोधः इत्येतत्त्रयमेव धात्वर्थप्रकरणे वैयाकरणानां परमः सिद्धान्तः। अन्याः सर्वाः अपि कारिकाः प्रायेण एतेषाम् अर्थानाम् अथवा एतेषां सिद्धान्तानां पूर्वपक्षनिराकरणपूर्वकं प्रतिपादनायैव प्रवृत्ताः। सिद्धान्तकथनं तु अनया कारिकया एव कृतम्। ततः तृतीयकारिकायां तत्र द्वितीयकारिकायाः व्याख्याने कौण्डभट्टेन कर्तृकर्मणोः तिङर्थत्वं पूर्वपक्षनिराकरणपूर्वकं साधितम्। तृतीयकारिकायां फलव्यापारयोस्तत्र फले तङ्यक्चिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम् इत्यनेन यगादयः कर्मद्योतकाः शबादयश्च कर्तृद्योतकाः। तिङ्प्रत्ययैरेव कर्ता कर्म इति अर्थद्वयमपि बोध्यते उच्यते। क्व कर्तुः बोधः क्व कर्मणः बोधः इति सन्देहे यगादयः कर्मद्योतकाः शबादयश्च कर्तृद्योतकाः इति औत्सर्गिकः नियमः तृतीयकारिकया उक्तः। तदपवादाश्च चतुर्थ्यां कथिताः। उत्सर्गोऽयं कर्मकर्तृविषयादौ विपर्ययात् तस्माद् यथोचितं ज्ञेयं द्योतकत्वं यथागमम्। अयम् औत्सर्गिकः नियमः कर्मकर्तरि बाधितः, अर्थात् कर्मकर्तृप्रयोगे पच्यते ओदनस्वयमेव इत्यादिषु कर्तृवाचके अपि लकारे यगादयः दृश्यन्ते कर्मवद्भावविधानात्। एवम् अबोधि क्रमादमुं नारद इत्यबोधिसः इत्यादिषु कर्तृर्थे एव चिण् प्रत्ययः विधीयते। इत्थञ्च औत्सर्गिकोऽयं नियमः वस्तुतः कुत्र कर्तृबोधकत्वं कुत्र कर्मबोधकत्वम् इत्यादि यथा औचित्यं यथागमं नाम यथाशास्त्रं ज्ञेयम् इति कथितम्। ततः द्वितीयकारिकायां फलव्यापारयोः धातुः इत्यादि यः सिद्धान्तः कथितः तस्य साधनार्थं प्रवर्तन्ते भट्टोजीदीक्षिताः। तत्रादौ पञ्चमकारिकायां सर्वविधव्यापारस्य तथा फलस्य च वाच्यत्वं साधयन्ति। कस्माद्वाच्यः व्यापारः फलं कस्माच्च वाच्यम् इति भिन्नम्। आदौ वाच्यत्वं साधितम्। अर्थः वाच्योपि भवति अवाच्योपि भवति. All meaning need not be वाच्य. So when we are saying vachya, we mean that which is directly expressed by a word.
श्लोके यथा परमलघुमञ्जूषायाम् अधीयते वाच्यवाचकभावः नाम शक्तिः शक्त्या यः अर्थः प्रतीयते स एव वाच्यार्थः सः तेषां वाच्यार्थत्वम् आदौ साधयन्ति सर्वविधोऽपि व्यापारः नाम आत्मनिष्ठः कृतिरूपः व्यापारः शरीरनिष्ठः भूतकारादिश्च सर्वोऽपि वाच्यः फलमपि वाच्यम् व्यापारो भावना सैवोत्पादना सैव च क्रिया क्रियो अकर्मकतापत्तेर्न हि यत्नोऽर्थयिष्यते इति कथयता दीक्षितेन सर्वविधस्यापि व्यापारस्य वाच्यत्वं साधितम् तत्र मीमांसकेषु केचन लिङ् लकारे एव भावना वाच्या अन्यत्र लडादिषु भावना अवाच्या इति कथयन्ति नैयायिकाः कृतिरेव वाच्या न तु व्यापारः शरीरनिष्ठस्य व्यापारस्य वाच्यत्वं नास्ति इति कथयन्ति जानाति करोति इत्यादिषु व्यापारमात्रं वाच्यं फलस्य अवाच्यत्वम् इत्यादि अपि नैयायिकानां मतम् एतेषां सर्वेषां निराकरणपूर्वकं सर्वविधः व्यापारः फलञ्च वाच्यम् इति पञ्चमकारिकया साध्यते अतएव अर्थात् फलव्यापारयोः उभयोः वाचकत्वादेव क्री धातोः सकर्मकत्वं कर्मकर्तरि कर्मवद्भावश्च संगच्छते इति षष्ठीकारिका तत्र पञ्चमकारिकायामपि दृष्टं यदि फलं व्यापारः इत्युभयं वाच्यं न स्यात् तर्हि सकर्मक अकर्मक विभागस्य उच्छेदापत्तिः स्वार्थ फल व्यधिकरण व्यापारवाचकत्वं सकर्मकत्वम् अथवा स्वार्थ व्यापार व्यधिकरण फलवाचकत्वं सकर्मकत्वम् इत्यादि रीत्या सकर्मकत्वस्य लक्षणमेव वक्तुम् अशक्यं फलव्यापारयोः उभयोः वाच्यत्वं विना यदा उभयोः वाच्यत्वम् अभ्युपगम्यते तदैव सकर्मकता सिद्ध्यति अतएव क्रियते घटस्वयमेव इत्यादिषु क्री धातोः कर्मकर्तरि कर्मवद्भावः अपि भवति इति प्रतिपाद्य कर्मवद्भावस्य नियमः अपि कारिकया उक्तः यद्यपि साक्षात् धात्वर्थेन सह असम्बद्धः so this karika is not directly related to धात्वर्थ प्रसंगवशात् कर्मवद्भावः कुत्र भवति कुत्र न भवति इति उच्यते निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणि इति सिद्धान्तोऽत्र व्यवस्थितः अनेन किं साधितं व्यापारः फलञ्च वाच्यम् कस्य वाच्यं व्यापारः फलञ्च धातुवाच्यम् इति वैयाकरणाः किन्तु फलं धातुवाच्यं भावना अथवा व्यापारः तिङ्वाच्यः आख्यातवाच्य इति मीमांसकानां मतं तस्य खण्डनार्थं प्रवृत्ता अष्टमी कारिका तस्मात् करोतिर्धातोः स्याद् व्याख्यानं नत्वसौ तिङां पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि इति एषा कारिका अस्माभिः अधीयमाना अस्ति तत्र मीमांसकानां मतम् आख्यातवाच्यैव भावना न तु धातुवाच्य तत्र प्रमाणत्रयम् उपस्थापयन्ति मीमांसकाः आदौ प्रत्ययार्थप्राधान्य न्यायः प्रकृतिप्रत्ययौ सहार्थं ब्रूतः तत्र प्रत्ययार्थः प्रधानं भावप्रधानमाख्यातम् इति यास्कवचनात् तिङन्ते भावनायाः प्राधान्यं ज्ञायते अतः सा भावना प्रत्ययार्थः एव न तु धात्वर्थः तदागमन्यायः तदागमे हि यद्दृश्यते तस्य ज्ञानं यथा इतरेषाम् इति सोऽपि मीमांसकन्यायः यथा पचति इत्यत्र आख्यात नाम तिङ् प्रत्ययस्य आगमे भावना प्राधान्यं दृश्यते पाचकः इत्यादिषु तिङ् प्रत्ययस्य अभावे भावना प्राधान्यमपि न दृश्यते एवञ्च अन्वयव्यतिरेकाभ्यां भावना तिङर्थः अथवा आख्यातार्थः इति साधयन्ति किञ्च विवरणबलात् पचति इत्यस्य पाकं करोति इति विवरणं दीयते तत्र पाकम् इति धात्वंशं बोधयति करोतिः प्रत्ययांशं बोधयति करोतिश्च केवल यत्नार्थकः अथवा भावनार्थकः अतः करोतिना विवरणात् भावना प्रत्ययार्थः इति तिसृभिः युक्तिभिः मीमांसकाः भावनायाः आख्यातवाच्यत्वं साधयन्ति तत्र प्रत्येकं निराक्रियते वैयाकरणैः
फलमात्रस्य धात्वर्थत्वे यदि फलमात्रं धात्वर्थः भावना आख्यातार्थः इत्यङ्गीक्रियते तदा ग्रामो गमनवान् इति प्रयोगापत्तिः। यतोहि गमनम् इत्यत्र भावार्थे नुल् प्रत्ययः स च प्रत्ययः भावो नाम धात्वर्थः इत्यनेन धात्वर्थमात्रं बोधयति। यदि धात्वर्थः फलं तर्हि गमनम् इत्यस्य संयोगः इत्यर्थः। संयोगस्तु ग्रामे अपि अस्ति, यथा चैत्रे तथा ग्रामे संयोगः द्विनिष्ठः, अतः ग्रामो गमनवान् इति प्रयोगापत्तिः। वस्तुतस्तु नेष्यते, यतोहि गमनम् इत्यनेन अस्मन्मते वैयाकरणमते उत्तरदेशसंयोगः तदनुकूल व्यापारः, व्यापारस्यापि धात्वर्थत्वात् भावो नाम धात्वर्थः भावप्रत्ययैः भावप्रत्ययान्तैः धात्वर्थः एव बुध्यते इत्यतः उत्तरदेशसंयोगानुकूलव्यापारः गमनशब्दस्य अर्थः। तथा सति व्यापारः कर्तरि एव अस्ति, अतः चैत्रः गमनवान् इत्येव प्रयोगः ग्रामो गमनवान् इति प्रयोगः न भवति वैयाकरणमते। यदि फलमात्रं धात्वर्थः इति स्वीक्रियते तर्हि तादृशस्य प्रयोगस्य आपत्तिः। किञ्च तत्र मीमांसकैरुच्यते अस्तु भावप्रत्ययस्य धात्वर्थत्वम् इति मास्तु घयादेः अनुकूलव्यापारवाचकत्वम् अर्थः। धात्वर्थानुकूलव्यापारः भावप्रत्ययार्थः इति यदि वदन्ति तर्हि भावे इति विशिष्य विधानस्यैव वैयर्थ्यम्। यथा लः कर्मणि च भावे च इत्यत्र अनुवृत्तेन कर्तृपदेन धर्मपरकत्वात् कर्तृत्वं भावना इत्यर्थः मीमांसकैः स्वीक्रियते। तथैव कर्तरिकृत् इत्यत्रापि कर्तृपदेन धर्मपरकत्वे अर्थे भावना कर्तृत्वं नाम भावना व्यापारः अनुकूलव्यापारः इत्यर्थः ज्ञातुं शक्य एव। तथा सति पृथक् भावे इति विधानस्य वैयर्थ्यम्, अतः तादृशः अर्थः अपि स्वीकर्तुं न शक्यते इति तन्निराकृतम्। नव्यमीमांसकानां मते फलव्यापारौ धात्वर्थः तद्व्यापारानुकूला कृतिरूपा भावना प्रत्ययार्थः। यथा नैयायिकाः तथा नव्यमीमांसकाः अपि फलं व्यापारं च धात्वर्थत्वेन अङ्गीकुर्वन्ति। कृतिः आत्मनिष्ठः भावना नाम कृतिः प्रत्ययार्थः इति वदन्ति, तस्याः एव प्राधान्यम् इति च तत्तु न युज्यते। यतोहि व्यापारे धातोः शक्तिकल्पना पुनः तिङ्प्रत्ययस्यापि कृतौ शक्तिकल्पना इत्यादि गौरवम्। तदपेक्षया सर्वविधस्यापि व्यापारस्य धातुवाच्यत्वकल्पनमेव लाघवम् इत्यतः फलव्यापारयोः धात्वर्थत्वं साधयन्ति वैयाकरणाः। किञ्च मीमांसकैः युक्तित्रयं प्रतिपादितं। प्रत्ययार्थप्राधान्यन्यायः तदागमन्यायः विवरणम् इति। एतत्त्रयमपि अधुना निराक्रियते। प्रत्ययार्थप्राधान्यन्यायाङ्गीकारे किं भवति? पक्ववान् पाकं कृतवान् इति विवरणं दृश्यते। पक्ववान् इति क्तवत्वन्तः शब्दः, तस्य विवरणं भवति पाकं कृतवान्। प्रकृतिप्रत्यययोः प्रत्ययार्थः एव प्रधानम् इति न्यायः यदि स्वीक्रियते तर्हि पाकम् इत्यत्र पाक इति शब्दात् पाकपदार्थः अम् इत्यनेन कर्मत्वं कर्म बोध्यते, अतः पाकम् इत्यनेन कर्मणः प्राधान्येन बोधः। कृतवान् इत्यत्र धातुना उत्पत्तिः बोध्यते, तवतु इति प्रत्ययेन कर्ता बोध्यते। एवञ्च कृतवान् इत्यत्र कर्तुः प्राधान्यम्। पाकम् इत्यत्र कर्मणः, कृतवान् इत्यत्र कर्तुः। कर्म कर्त्रोः परस्परम् अन्वयः एव न भवति। किमर्थम्? क्रियायाम् एव कारकाणां सर्वेषामपि अन्वयः, परस्परान्वयः नास्ति। वैयाकरणा अपि वदन्ति, मीमांसकाः अपि वदन्ति, कारकाणां क्रियायामेव अन्वयः न तु परस्परम् इति। एवं सति पाकं कृतवान् इति विवरणे परस्पर अन्वयः एव न भवति। प्रकृत्यर्थस्य प्रत्ययार्थस्य च प्रकृत्यर्थः कर्म, प्रत्ययार्थः कर्ता, प्रकृतिप्रत्ययार्थयोः परस्पर अन्वयस्यैव अभावे प्राधान्यस्य विचारः कथम् उद्भवति? प्राधान्यविचारं कर्तुमेव न शक्नुमः, अतः अयं न्यायः अङ्गीकर्तुं न शक्यते। तदा मीमांसकैरुच्यते क्रियाकारकभावेन अन्वये क्रियात्वमपेक्षितं कारकाणां सर्वेषां
क्रियायामेव अन्वयः इति सत्यं, किन्तु सम्बन्धसामान्येन परस्परम् अन्वयं कुर्मः न तु क्रियाकारकभावेन इति उच्यते चेत् तदपि न शक्यते योग्यता विरहात्। यत्र योग्यता तत् प्रयोजकरूपवत्वम् अस्ति, अन्वयप्रयोजकरूपवत्वं सा एव योग्यता, तत्रैव परस्पर अन्वयः शक्यते। अत्र तु क्रियात्वमेव कारकान्वयितावच्छेदकम्, अर्थात् यत्र क्रियात्वं तत्रैव कारकाणाम् अन्वय संभावना। क्रियाकारकभावेन वा अन्वयः भवतु, सम्बन्धसामान्येन वा अन्वयः भवतु, तत्र अन्वये प्रयोजकं भवति क्रियात्वं। क्रियात्वस्य अभावे अन्वय एव न भवति। अतः यदि प्रत्ययार्थप्राधान्यन्यायः अङ्गीक्रियते तर्हि पक्ववान् इत्यत्र प्रकृतिप्रत्ययार्थयोः परस्पर अन्वयः एव नास्ति, तथा सति प्राधान्यविचारः कर्तुम् अशक्यः इत्येतावत् गतवर्गे अधीतम्। Any questions? We do keep going back to the initial stuff every class. I mean, I do start every class with a recap of everything that we have done before, which is deliberate because it is a text at this advanced level. Unless we go through it again and again, it is difficult to remember or retain the flow of argument. Okay, so punah punah shravanena va संस्कारः मनसि तिष्ठतु इति धिया पुनरावर्तने समययापनं क्रियते. So even though the new ground we cover is possibly less because of the time we spend in punaravartana, I think it is useful because you need to, for us to retain whatever we have studied rather than just trying to finish the text or complete the portion. Okay? And as you can see, henceforth the text does become easier. Okay, as you go on, it is possible to understand it much more easily. So vastutastu प्रत्ययार्थः प्रधानम् इत्यस्य यः प्रधानं सः प्रत्ययार्थ एव इति वा यः प्रत्ययार्थः सः प्रधानमेव इति वा न अर्थः। प्रकृतिप्रत्यययोः सह अर्थं भूतः तत्र प्रत्ययार्थः प्रधानम् इत्युच्यते। तस्य कः अर्थः? वाक्ये प्राधान्यं प्रत्ययार्थस्यैव प्राधान्यम् अथवा यः प्रत्ययस्य अर्थः सः प्रधान एव भवति न कदाचित् गौणः इति वा वक्तुं न शक्यते इति वा नार्थः। किमर्थम्? अजा अश्वा छागी इत्यत्र स्त्री प्रत्ययार्थे स्त्रीत्वस्यैव प्राधान्यापत्तेः छाग्यादेः अनापत्तेश्च। अजा इति पदमस्ति। अज शब्दात् टाप् इति स्त्री प्रत्यये अजा इति निष्पाद्यते। तत्र अज इत्यस्य कः अर्थः? अजव्यक्तिः, अ पर्टिक्युलर् कैण्ड् आफ् एनिमल्, सः अर्थः। टाप् इति प्रत्ययस्य स्त्रीत्वम् अर्थः। इदानीं मिलितयोः प्रकृतिप्रत्यययोः अजा इत्यनेन कः अर्थः? स्त्रीत्वविशिष्टा अजव्यक्तिः। So does aja mean a goat which is endowed with the attribute of femininity or stritvam, or ajavyaktigatam stritvam? Does it mean the stritva as embodied in an ajavyakti? So kasya pradhanyam? Stritvasya pradhanyam va ajavyaktehe pradhanyam va? अजा इत्यनेन तु अजव्यक्तिरेव किल बुध्यते। स्त्रीत्वविशिष्टा अजव्यक्तिः इत्येव बोधः, न तु अजव्यक्तिगतं स्त्रीत्वम्। So you cannot say that aja means what? It means stritva. It means the property of being female as embodied in an aja. So that is not how we understand. We understand it as an aja which has the property of stritva. अतः यदि प्रत्ययार्थः यः प्रधानं सः प्रत्ययार्थ एव इति अथवा यः प्रत्ययार्थः सः प्रधानमेव इति नियमः क्रियते, तर्हि अत्र स्त्रीत्वस्य एव प्राधान्यं स्यात्।
न तु इष्यते. So we do not want stritva to be pradhana here. That is not how we understand the word. Therefore, this nyaya is just kintu utsargaha ayam. Utsargaha nama prayikaha athava samanya niyamaha. Generally, as we say in case of Pachakaha or in case of Dasharathihi, prayena prakriti pratyayarthayoh madhye pratyayarthasya pradhanyam drishyate ityeva natu ayam niyamaha. So it is not a rigorous rule. विशेष्यत्वादिना बोधस्तु तथा व्युत्पत्त्यनुरोधात्. वाक्ये इदानीम् एकं पदं तत्र प्रकृतिः प्रत्ययः अस्ति. पुनश्च यदा वाक्ये बहूनि पदानि सन्ति तत्र कस्य प्राधान्यं कस्य अप्राधान्यम् इत्यादि तु व्युत्पत्त्यनुरोधात्. यथा ज्ञानस्य व्युत्पत्तिः, हाउ यू आर ट्रेन्ड, तथा बोधः भवति. अत एव नैयायिकानां प्रथमान्तविशेष्यकः एव बोधः. कस्माद् वाक्यात् कीदृशो बोधो जायते इति प्रश्ने यो यथा व्युत्पन्नस्तस्य तादृगेव इति स्थितिः इति शब्दकौस्तुभे दीक्षिताः वदन्ति. You hear a sentence, तस्माद् वाक्यात् कीदृशः बोधः भवति इति चेत् यथा व्युत्पत्तिः तथा बोधः. The way you are trained, that is how you understand it. अतएव चैत्रः पचति इति एकस्यैव वाक्यस्य विक्लित्यनुकूल व्यापारानुकूल कृतिमान् चैत्रः इति नैयायिकैः बुध्यते. एतदेव वाक्यं नैयायिकैः प्रथमान्तस्य विशेष्यत्वेन बुध्यते. चैत्राश्रयः विक्लित्यनुकूलः व्यापारः इति वैयाकरणैः व्यापारविशेष्यत्वेन बुध्यते. So even though the sentence is the same, so Naiyayikas understand this. So whatever arguments you do, Naiyayika Siddhanta is there and Vaiyakarana Siddhanta is ours. So this is how we understand it because of the Vyutpatti. That is our training. That is how we are trained to look at words. Atayeva Visheshyatvadina bodhastu Vyutpatyanurodhat. अतएव नैयायिकानां प्रथमान्तविशेष्यकः एव बोधः. So that does not actually depend on prakrityartha being pradhana or pratyayartha being pradhana. So pradhanya does not lie within the word itself. It lies in how we understand or interpret the word or sentence based on our inclination or our training. लक्षणायाम् आलङ्कारिकाणां शक्यतावच्छेदक प्रकारक एव बोधः न नैयायिकादीनाम्. And it is not only in this. अत्रैव एतादृशः भेदः इति न. अन्यत्रापि बोधे शास्त्रेषु परस्परं वैरुध्यं वा विवादो वा दृश्यते एव. यथा लक्षणा गङ्गायां घोषः इत्यस्ति. लक्षणायाः सुप्रसिद्धम् इदम् उदाहरणम्. तत्र गङ्गाशब्दस्य गङ्गातीरे लक्षणा इति अङ्गीक्रियते. अतः गङ्गायां घोषः इत्यस्य गङ्गातीरे घोषः. अत्र गङ्गाशब्दस्य गङ्गा इति गङ्गाप्रवाहः शक्यार्थः, तीरं लक्ष्यार्थः. इदानीं बोधः कथं भवति गङ्गाशब्दस्य? आलङ्कारिकमते गङ्गात्वप्रकारकः तीरविशेषकः बोधः. तीरमेव विशेष्यं. सो तीर इस् द फैनल् मीनिङ्ग्, स एव लक्ष्यार्थः. तत्र प्रकारः नाम विशेषणं किं? गङ्गात्वं तद्धर्मः. तत्र किं निष्ठा सः तद्धर्मः कः इति चेत् शक्यतावच्छेदकस्यैव प्रकारत्वम् अङ्गीकुर्वन्ति आलङ्कारिकाः. सो गङ्गात्वप्रकारकः तीरविशेषकः बोधः. सो दे अंडरस्टैंड इट as तीर as identified by the property or attribute of गङ्गात्व. अतएव गंगागत शैत्य पावनत्वादि प्रतीति सिद्धिः. वस्तुतः गंगायां घोषः इत्यनेन किं बोद्धुम् इष्यते? गंगातीरे घोषः, सः घोषः गंगायाः अत्यन्तं निकटे वर्तते. अतः गंगायां गंगा प्रवाहे ये गुणाः शैत्यं पावनत्वम् इत्यादयः ते घोषेऽपि सन्ति. सो गंगागतानां शैत्य पावनत्वादि धर्माणां घोषे आरोपः लक्षणया क्रियते. सो दैट इज द इंटेंट ऑफ लक्षण. Why not directly say Ganga Tire Ghoshaha? So by using Ganga, the term Ganga, it brings in the attributes of the Ganga river itself, which is the Shaitya or Pavanatva.
Ataha, the identifying attribute for the tira here. So normally katham bhavati samanyatah yatra shakyarthah tatra tiram ityukte tiratva prakarakah tira visheshakah. So tira is identified by the attribute of tiratva and Ganga is identified by the attribute of Gangatva. Kintu अत्र यत्र लक्षणया अर्थः बुध्यते तत्र गंगात्व प्रकारकः तीरविशेषकः बोधः इति आलंकारिकसमयः. Okay, आलंकारिकाः means the अलंकारशास्त्रज्ञाः. Okay, those who poetics यथा ध्वन्यालोकः वा साहित्यदर्पणः वा ये काव्यस्य व्याख्यानार्थं प्रयतन्ते ते आलंकारिकाः. So even though we say alankara, it is not actually just alankara. We call it sahitya shastra or kavya shastra. So the analysis of kavyas or poetics. ते अपि एतेषां विश्लेषणं कुर्वन्ति कथम् अर्थबोधः इति. अतः तन्मते गङ्गात्वप्रकारकः तीरविशेषकः बोधः. In a lakshana, you are identifying the lakshyartha as endowed with the attribute of the shakyartha. शक्यतावच्छेदक प्रकारकः लक्ष्यार्थबोधः इति आलंकारिकाणां मतं. किन्तु नैयायिकाः नाङ्गीकुर्वन्ति. नैयायिकानां मते तीरत्व प्रकारकः तीरविशेषकः बोधः. तत्र यल्लक्ष्यतावच्छेदकं तत्प्रकारकः एव बोधः इति नैयायिकाः. परस्परं वैरुध्यम् अस्ति. अतः अत्र विशेषणं किं गंगात्वं वा तीरत्वं वा इति चेत् आलंकारिकाणां गंगात्वं नैयायिकानां तीरत्वम् इत्येव वक्तव्यम्. You cannot further determine there. So that is not dependent on the word itself. Okay, so that is what he is trying to say. The pradhanya or apradhanya of something, whether you see a prathamanta pada as mukhya or vyapara as mukhya or as bhavana as mukhya or pradhana, it depends on your viewpoint. What is the siddhanta with which you are using it? See, we view everything in the framework of our siddhanta. So why do we fight over whether vyapara is mukhya or Prathamantapada is mukhya? Because we have a framework in Vyakarana and we are trying to fit everything into that framework. Whereas Nayayikas do the same, their framework is different. That is why they have different bodha, and a Mimamsaka will again have a different bodha. So that will depend on their vyutpatti and not on the word itself. Atayeva अत्र पूर्वमुक्तं विशेष्यत्वादिना बोधस्तु तथा व्युत्पत्त्यनुरोधात्. अतएव नैयायिकानां प्रथमान्तविशेष्यक एव बोधः, लक्षणायाम् आलङ्कारिकाणां शक्यतावच्छेदकप्रकारक एव बोधः, न नैयायिकादीनाम्. किञ्च घटः कर्मत्वम् आनयनं कृतिः इत्यादौ विपर्ययेणाभिव्युत्पन्नानां नैयायिकनव्यादीनां बोधः न तु तद्व्युत्पत्तिरहितानाम्. अत्र घटः कर्मत्वम् आनयनं कृतिः इत्यस्ति. तेन किं बुध्यते? What do you understand from it? Any of you? If somebody says घटः कर्मत्वम् आनयनं कृतिः, what do you understand? What is the whole meaning of that? If you are given a set of these four words, Ghataha, Karmatvam, Anayanam, Kritihi. So what is the meaning that you derive as a whole? Do you derive any meaning out of it? Yes or no? No answers? I mean, I'm not expecting you to answer that, what you understand. Do you understand anything out of it or not? That's all my question. Then I say, if you just say Ghataha, Karmatvam, Anayanam, Kritihi, do you understand something or not?
Okay, so the replies I've received are very useful because it shows that exactly what he is saying is correct. Anubhava siddhatvam pratipadayati. So the replies are, it is not a complete sentence, or we need more information. Why? You cannot make out the relation between these words. You have ghataha karmatvam anayanam kritihi tan nirakangshameva anyesham tu. Unless you are trained in a specific way of thinking, tan nirakangshameva. These four words are nirakanksha. When I say ghataha karmatvam anayanam kritihi, we cannot make any connection between these words because they are nirakanksha. They do not have akanksha for each other. But for somebody who is trained in the Nayayika school, this means ghatam anaya. Ghatam anaya iti vakyam yadasti, tatra ghata iti padasya घटः अर्थः, अम् इति प्रत्ययस्य कर्मत्वम् अर्थः, आङ् पूर्वकः नी धातुः तस्य आनयनम् अर्थः, प्रत्ययः तिङ् प्रत्ययस्य कृतिः इत्यर्थः. एवञ्च घटः कर्मत्वम् आनयनं कृतिः इत्युक्ते घटम् आनय इति व्युत्पन्नानां नैयायिकनव्यादीनां बोधः भवति. If you are trained with the Nyaya system, you will understand it out of those. Anyesham tu tan nirakangshameva. But for others who do not have that vyutpatti, these will not make a sense. Okay, so for Nayayikas, the bodha arising out of Ghatam Anaya is the same bodha that arises out of Ghataha Karmatvam Anayanam Kritihi. Viparyayena api, even if you say Ghata, that is you reverse that ghata and viparyayena api, even if they are not in that order, vyutpannanam nayayika navyadinam bodhaha bhavati. So it depends on how you are looking at it, your training, and not exactly on the pradhanya of the words. Natu tad vyutpatti rahitanam. येषां तु सा व्युत्पत्तिः नास्ति, अर्थात् घटपदस्य घटः अर्थः, पदस्य कर्मत्वम् अर्थः. So even though you know Sanskrit, I mean, forget the general audience, even for those who know some other shastra, who are trained in a shastra other than Nyaya, they will not be able to get that bodha out of these words. Anyesham tu tan nirakangshameva ityadikam sangachyate. All this fits only when you accept that the pradhanya, that is visheshana and visheshya bhava, relating words to each other on visheshana visheshya bhava in a sentence depends on vyutpatti and not exactly on what is pradhana or apradhana in that word. Those meanings are there, kintu kasya pradhanyam kasya na ityadikam tu vyutpatti anusarameva bhavati. एवञ्च घटः कर्मत्वम् आनयनं कृतिः इत्युक्तेपि घटकर्मक आनयनानुकूला कृतिः इति बोधः नैयायिकानां भवति, न तु अन्येषाम्. अत एव प्रधानप्रत्ययार्थवचनम् अर्थस्यान्यप्रमाणत्वात् इत्याह भगवान् पाणिनिः. पाणिनिसूत्रमेव अस्ति वस्तुतः, प्रधानप्रत्ययार्थवचनम् अर्थस्यान्यप्रमाणत्वात्. ततः पूर्वसूत्रमस्ति तदशिष्यं संज्ञाप्रमाणत्वात्, ततः अशिष्यम् इति अनुवर्तते. So in this section, some 4 or 5 sutras, Panini defines those things which cannot be determined by the shastra. Ashishyam, shastum ayogyam athava ashakyam, that which cannot be defined by shastra. Ashishyam ashishyam ityeva kathayati. Tatra pradhana pratyayartha vachanam, अर्थात प्रधानं प्रत्ययार्थः इति वचनं न कार्यम्. अशिष्यं तादृशम् एकं सूत्रं न क्रियते. किमर्थम्? अर्थस्य नाम तथा बोधस्य अर्थावगमनस्य अन्यप्रमाणत्वात्. It depends on other things, it does not depend on a shastra. So Panini very clearly states, I cannot dictate the meaning. I cannot dictate that pratyayartha is pradhana or prakrityartha is pradhana, because understanding that pradhanya depends on other things. Anya pramanam vyutpatti anusaritvad eva saha bodhaha.
तस्य सिद्धान्तकौमुद्याम् अस्य सूत्रस्य अर्थः एवं प्रत्ययार्थः प्रधानम् इत्येवं रूपं वचनम् अशिष्यं न शासनीयम् कुतः अर्थस्य लोकत एव सिद्धेः तादृशः अर्थः अर्थस्य प्राधान्यं च लोकव्यवहाराद् व्युत्पत्त्या वा सिद्ध्यति न तु शास्त्रेण सो शास्त्र cannot control how you understand a particular thing अत एव तदाधृत्य प्रकृतिप्रत्ययोः प्रत्ययार्थस्य प्राधान्यम् इति न्यायम् आधृत्य भावना प्रत्ययार्थः एव इति वादः न तिष्ठति एवं सत्यपि नियामकापेक्षणे च so even though it is true किम् उक्तं मीमांसकमतस्य उपकारत्वेन प्रस्तुतं वचनं निर्मूलं नाम मीमांसकाः वदन्ति प्रकृतिप्रत्ययार्थन्यायेन भावना प्रत्ययार्थः इति तद् वचनमेव निर्मूलं so we have proved that that vachana will not stand the first thing तस्मिन् न्याये अङ्गीकृते पक्ववान् पाकं कृतवान् इत्यत्र प्रकृत्यर्थप्रत्ययार्थयोः परस्परम् अन्वयः एव न भवति इति प्रतिपादितं किञ्च प्राधान्यस्य प्रकारस्य वा बोधः व्युत्पत्त्यनुसारेण भवति न तु केवलं वचनमाधृत्य इत्यपि प्रतिपादितम् एवञ्च एतद् वचनं निर्मूलं तथापि नियामक अपेक्षणे अस्तु तद्वा भवतु किन्तु इदानीम् आख्याते कस्य प्राधान्यम् इति नियामकं यदि किञ्चित् अपेक्षते तर्हि भावप्रधानमाख्यातम् इति वचनमेव गृह्यताम् इति सुधीभिः उक्तम् so we do not have a problem with भावप्रधानमाख्यातम् मीमांसकाः वदन्ति भावप्रधानमाख्यातम् इति यास्केन उक्तं प्राधान्यं च प्रत्ययार्थस्यैव अतः भावना प्रत्ययार्थः इति प्रत्ययार्थ प्राधान्यं नाङ्गीक्रियते किन्तु भावप्रधानमाख्यातम् इति तु अस्माभिरपि अङ्गीक्रियते अत्र आख्यातपदं धातुपरम् अतः धात्वर्थस्य भावनायाः एव प्राधान्यम् अङ्गीक्रियते न तु प्रत्ययार्थस्य भावनायाः अतः तेन कारणेन भावना प्रत्ययार्थः इति वक्तुं निरूपयितुं न शक्यते so that is the first yukti of Mimamsakas in which they say that the pratyayartha nyaya prakriti pratyayoho pratyayartha pradhanam iti nyayena bhavana pratyayavachya iti sadhayitum na shakyate dvitiya yuktihi tadagaman nyayah tadagame hi tat drishyate iti nyayah before that you mean to say that the difference in the Mimamsikas and Vairanikas is in the understanding of the Akhyata word? Yeah. Yes. Bhava Pradhanam Akhyatam. Yeah. So the Mimamsakas say it is Tinganta. Yeah. Mimamsakas say Akhyatam ityanena Tingantam Grhyate Tingante Bhavanayaha Pradhanyam Atah Pratyayarthaha iti Mimamsakaha. We say that okay, the akhyata here does not mean a tinganta at all, it means the dhatu iti tatra uchyate bhava pradhanam akhyatam sattva pradhanani namani iti askavachanam tatrapi sattva pradhanani namani ityatrapi nama shabdena pratipadikam गृह्यते एवं भाव प्रधानम आख्यातम इत्यत्र आख्यातपदेन धातुः एव गृह्यते इति वैयाकरणानां सिद्धान्तः तदागमे हि इति न्यायः विवरणञ्च अतिव्याप्तम् इत्याह सो तदपि उक्तं किमुक्तं तदागमे हि तदृश्यते इति न्यायस्य विवरणं किं दत्तं पूर्वं स्मरन्ति वा मीमांसकमतं पूर्वमपि उक्तं पचति इत्यादौ आख्यातागमे आख्यातः नाम अत्र प्रत्ययः तिङ् प्रत्ययागमे भावनायाः प्राधान्येन प्रतीतिः भवति पाचकः इत्यादौ आख्यातस्य अभावे नाम तिङ् प्रत्ययस्य अभावे भावनायाः प्राधान्येन प्रतीतिः न भवति एवञ्च अन्वयव्यतिरेकाभ्याम् आख्यातागमे भावना प्राधान्यम् आख्याताभावे भावनायाः प्राधान्यं नास्ति इत्यतः अन्वयव्यतिरेकाभ्यां भावना आख्यातार्थः एव इति मीमांसकाः वदन्ति तच्च अतिव्याप्तं so that
will not hold. Kimartham kim kritam pakvam ityapi. So if you remember the karika, what was the beginning of the karika? Oh. तस्मात् करोतिर्धातोः स्याद् व्याख्यानं नत्वसौतिङाम् पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि तत्र करोतिः इति कृधातुना यत्र विवरणं क्रियते तद्विषये उच्यते पक्ववान् कृतवान् पाकं तत्र प्रत्ययार्थ प्रकृत्यर्थयोः परस्पर अन्वयः न भवति इति उक्तं किं कृतं पक्वमित्यपि इति कारिकायाः अन्तिमः भागः इदानीम् उच्यते तदागमे हि इति न्यायः विवरणञ्च अतिव्याप्तम् इत्याह किं कृतं पक्वम् इति क्रिया विवरणं प्रतीतिश्च पक्वम् इत्यत्र अपि इति तत्रापि भावना वाच्या स्यात् इति भावः पक्वम् इति पदमस्ति पच धातोः क्त प्रत्ययः भावार्थे क्त प्रत्ययः तदा पक्वम् पचो वः इत्यनेन तकारस्य स्थाने वकारादेशः पक्वम् इति रूपम् अत्र आख्यातस्य अभावे अपि पूर्वं किमुक्तम् आख्यातागमे एव भावनायाः प्राधान्यम् आख्यातस्य अभावे भावनायाः प्राधान्यं नास्ति इति उक्तं किन्तु पक्वम् इत्यादिषु भावार्थकृदन्तेषु आख्याताभावे अपि भावना प्राधान्यम् अस्त्येव तत्रापि भावना अस्ति अतः तत्रापि भावना वाच्या स्यात् इति भावः कृण्या विवरणं प्रतीतिश्च किं कृतम् इति पृष्टे पक्वं नाम पाकः कृतः इति कृञ् धातोः उपयोगेन विवरणं तदर्थस्य च प्रतीतिः पक्वम् इत्यत्रापि अस्ति न केवलं पचति इत्यत्र पाकं करोति इति करोति न विवरणं पक्वं किं कृतं पक्वं किं कृतवान् पक्ववान् नाम पाकं कृतवान् इत्यादि कृदन्तेषु अपि क्रिया विवरणं प्रतीतिश्च अस्ति अतः तत्रापि भावना वाच्या स्यात् इति भावः ननु अस्तु तिङः इव कृतामपि भावना वाच्या अस्तु भावना वाच्या इति चेत् अस्तु यथा तिङ् प्रत्ययस्य भावना अर्थः एवं कृत् प्रत्ययस्यापि भावना अर्थः इति भवतु इति चेत् तत्र यास्कवचन विरोधः कृत् प्रत्ययस्थले यदि भावना प्राधान्यम् अङ्गीक्रियते तर्हि सत्वप्रधानानि नामानि इति यास्कवचनेन विरोधः so you are insisting on the bhava pradhanam akhyatam you cannot forget sattva pradhanani namani tadapi vyaskena uktam nama nama pratipadikam tatra krudanteshu sattvasyaiva pradhanyam yaskena uktam natu bhavasya अतः तिङः इव कृतामपि भावना वाच्या इति वक्तुं न शक्यते तथा च उभयसाधारण्येन तत्प्रतीतेः यथा पचति इत्यत्र तिङन्तस्थले तथा पक्वं पचनम् इत्यादि कृदन्तस्थले अपि भावनायाः प्रतीतिः अस्ति उभयसाधारण साधारण मीन्स् कामन् सो यू सी द भावना in common यथा तिङन्तस्थले तथा कृदन्तस्थले तथा च उभयसाधारण्येन तत् प्रतीतेः उभयसाधारणो धातुरेव वाचकः पचति इत्यत्रापि भावना प्रतीतिः अस्ति पाकः पचनं पक्वम् इत्यादिषु अपि भावना प्रतीतिः अस्ति so there is a common factor and what is the common factor between these it is the dhatu उभयसाधारणः धातुरेव वाचकः इति भावः so it is common sense to assume that the common factor in these in pachati and pakvam the common factor is the pach dhatu so when you are getting bhavana in both sides so it is common sense to assume that the bhavana is coming from the dhatu and not from the pratyaya तथा च उभयसाधारण्येन तत्प्रतीतेः उभयसाधारणः धातुरेव वाचकः इति भावः भवद्रीत्या प्रत्ययार्थत्वात् प्राधान्यापत्तिश्चेति द्रष्टव्यम् यदि तथा नाङ्गीक्रियते यदि भावना एव
भावना प्रत्ययार्थः इत्येव उच्यते तर्हि अत्रापि प्रत्ययार्थस्य प्राधान्यात् कृदन्तस्थले सत्त्वप्रधानानि नामानि इति वचनवैरुध्येन भावनाप्राधान्यं भावकृदन्तस्थले वा भावनाप्राधान्यम् अङ्गीकर्तव्यं स्यात् तत्तु भवतः सिद्धान्तस्य इव विरुद्धः अतः उभयत्र धातुवाच्या एव भावना भावप्रधानमाख्यातम् इति वचनबलात् धात्वर्थस्य भावनायाः प्राधान्यं तिङन्तस्थले सत्त्वप्रधान्यानि नामानि कर्तरिकृत् इत्यादि वचनबलात् प्रत्ययार्थस्य नाम सत्त्वस्य कर्तुः वा अन्यस्य वा प्राधान्यं कृदन्तस्थले इति अङ्गीकर्तव्यम् इति वैयाकरणानां सिद्धान्तः. Any questions? Yes, Vanuprakash. Soumya ji, namaskar. Yeah. In one of the previous slides, you mentioned about Anvaya Vyatirekam. Yeah. I have a small question there. I've been listening to this in the first class also. You mentioned this. Let us say we have Yatra Dhumaha Tatra Agnihi is Anvayam. Yeah. And the Vyatirekam is Yatra Agnir Nasti Tatra Dhumapi Nasti. That is what I understand as Vyatirekam. Yes. So yatra ting pratyayah nasti tatra bhavanarthatvam nasti. Yatra ting pratyayah asti tatra bhavana asti. See, Anvaya and Vyatireka, it does not only mean, I mean, I think your question is whether is between the interchanging of Dhuma and Vanni. Is that the intention of your question? Yes, ma'am. Yes, ma'am. No. See, Anvaya, it's just together, being together, Sahacharya. And Vyatireka is one being found without the other. See, in Vyapti, when you are trying to do it as a Vyapti, there the relation matters. That is whether Dhuma comes from Agni or not. So in this case, what it means is only that where you find Ting Pratyaya, you find this Artha. Where there is no Ting Pratyaya, you do not have the Artha. That is what is meant by the Anvaya Vyatireka here. So it is not that technical this which you go in the Vyapti. Okay, when you say... Okay. Yeah. So it is just being association and dissociation. That is, they are found in association and being not found in dissociation. So we are not getting in the point of what is the, Vanhi Vyapya Dhumaha or what is Vyapaka Vyapya, etc. Earlier also in the, Yes, sorry. In the Guda and the Madhura, Yatra Guda Nasti Tatra Madhura Nasti, there also I think the same argument. Yes. It's not the Anvaya Vyatireka as in for the Vyapti Niyama. Okay, it is saying association and not being association. That's all. Thank you, ma'am. Yeah. Okay. So we will move on to the next Karika. Sadhakantaram aha. So he is continuing with the same thing. Kim sadhakantaram vyaparasya dhatvarthatve sadhakantaram nama anyam upayam aha kathayati. Atra kim प्रतिपादयितुम् इच्छति एतावता फलव्यापारयोः उभयोः वाच्यत्वं साधितम् इदानीं सः व्यापारः धातुवाच्यः एव तत् प्रत्ययवाच्यः इति प्रतिपादयति तत्र कानिचन प्रमाणानि प्रस्तुतानि अग्रेपि दृश्यते किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि किञ्च क्रियावाचकतां विना धातुत्वमेव न सो किं कार्यं पचनीयं च इत्यादि कृत्स्वपि हि दृष्टं so this is continuing from the previous one pakvavan kritavan pakam किं कृतं पक्वं किं कार्यं पचनीयम् इत्यादि कृत्स्वपि हि दृष्टम्. So one thing you have the kr dhatu everywhere as in thing, so in krit bhayatra asti kincha क्रियावाचकतां विना धातुत्वमेव न इति अर्थ द्वौ अर्धौ कारिकायाः. तत्र पूर्वं पश्यामः कार्यम् इत्यत्र ऋहलोर्ण्यत् इति कर्मणि ण्यत् कार्यम् इति पदमस्ति कार्यम् इत्यत्र कर्मार्थे ण्यत् प्रत्ययः तत्र लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रं ततः तयोरेव कृत्यक्तखलर्थाः इति सूत्रमस्ति. तयोः इत्युक्ते कर्मणि भावे च भावकर्मणोः एते प्रत्ययाः
क्त प्रत्ययः कृत्य प्रत्ययाः. So kritya is a subset of krit pratyayas. So there are 7 pratyayas: tavyat, tavya, aniyar, yat, nyat, kyap and kelimar. Okay, so these 7 pratyayas are called krityas. Kta pratyayah khalarthaah. खल् अस्ति तदर्थकाः अन्ये प्रत्ययाः सन्ति. एते सर्वेपि तयोरेव नाम भावकर्मणोरेव भवन्ति इति सूत्रम्. एतद्बलात् कार्यम् इत्यत्र कर्मणि ण्यत् प्रत्ययः दृश्यते. पचनीयम् इत्यादौ च अनीयर्. सो अनीयर् इत्यपि कृत्य प्रत्ययः. कर्तरि कृत् इति सामान्यमनुशासनम्. Okay, you should remember that कर्तरि कृत् is a general sutra. So there are exceptions. भावे इति विशिष्य विधीयन्ते. तयोरेव कृत्यर्थकलार्थाः इत्यनेन भावकर्मणोः कर्मार्थे अपि एते प्रत्ययाः विधीयन्ते. अतः पचनीयम् इत्यादौ च अनीयर्. कर्मार्थे अनीयर्. ओदनः पचनीयः, यवागुः पचनीया, अन्नं पचनीयम्. So you see the relation between the object. कर्मार्थे अनीयर् प्रत्ययः. एवं कार्यम् इत्यपि कटः कार्यः, विक्लिप्तिः कार्या, पठनं कार्यम् इत्येवं कर्मणि ण्यत् प्रत्ययः कर्मणि अनीयर्. आदिना सो किं कार्यं पचनीयं च इत्यादि दृष्टं हि कृत्स्वपि. आदिना ज्योतिष्टोमयाजी इत्यादौ करणे उपपदे कर्तरि णिनिः. ज्योतिष्टोमयाजी ज्योतिष्टोमेन इष्टवान् इत्यर्थे करणे यजः इति सूत्रेण करणे उपपदे. So when karana is the upapada, yaj dhatoh kartrarthe nini pratyayah vidhiyate. So what is common to all these? We have different karaka relationships. We see kartrarthe krit pratyayah bhavati, karmarthe bhavati, karane upapade bhavati, evam apadane aniyar bhavati. दानी दातव्यम् अस्मै दानीयः विप्रः. अधिकरणार्थे प्रत्ययाः भवन्ति. रमन्ते योगिनः अस्मिन् इति रामः. अपादानार्थे भवन्ति. एवं सर्वेषु कारकेषु कारकार्थेषु प्रत्ययाः विधीयन्ते. कारकत्वं कथं सम्भवति? एते च क्रियायोगमन्तरेण असन्तः. एते नाम कारकबोधकाः प्रत्ययाः. यत्र प्रत्ययविधाने कारकम् आश्रीयते ते क्रियायोगम् अन्तरेण असन्तः. क्रियायोगं विना कारकत्वं नास्ति. सो गतवर्गेऽपि दृष्टं कारके इत्यधिक्रियते. करोति इति कारकं. यत्र क्रियायोगः क्रियात्वम् एव कारकान्वयितावच्छेदकत्वं. क्रियात्वम् अस्ति चेदेव कारकत्वम्. अतः क्रियायोगम् अन्तरेण असन्तः असम्भवन्तः. यदि क्रिया नास्ति तर्हि प्रत्ययानाम् असम्भवः. असन्तः तद्वाच्यतां बोधयन्ति. तेनैव किं बुध्यते? धातोः व्यापारवाचकत्वं बोधयन्ति. यतोहि धातोः इदानीं पच् इति धातोः कर्मणि प्रत्ययः विधीयते. तस्य कर्मणः कुत्र अन्वयः? व्यापारे क्रियायाम् अन्वयः वक्तव्यः. कुत्र अस्ति क्रिया इति चेत् धातौ. धातुना उच्यते इत्येव किल वक्तव्यम्. You are saying the dhatu pach or any dhatu gets a pratyaya in the sense of karma. So to tell that it is a karma, you need a kriya. If there is no kriya, it cannot be a karma. So where is the kriya? So there is only dhatu. Ataha tena dhatuna kriya uchyate iti angīkartavyameva. Ete cha kriyayogam antarena asantaha तद्वाच्यतां बोधयन्ति. विना क्रियां कारकत्व असंभवेन तद्वाचक प्रत्ययस्यापि असंभवात्. क्रिया नास्ति चेत् कारकं नास्ति, कारकवाचकः प्रत्ययस्तु नास्त्येव. न च गम्यमानक्रियामादाय कारकयोगः इति भाट्टरीतिः युक्ता. तत्र भाट्टाः नाम मीमांसकाः वदन्ति गम्यमाना क्रिया यद्यपि क्रिया साक्षात् नोच्यते तथापि कारकमस्ति. कारकं च क्रियां विना अनुपपन्नम् इत्यतः क्रिया गम्यते. So we infer the presence of kriya, it is not directly expressed iti bhattaritihi. Bhattaha mimamsakaha tesham ritihi na yukta, na cha yukta.
आख्यातेऽपि तथात्वापत्तौ तत्रापि भावनायाः वाच्यत्व असिद्ध्यापत्तेः। एवं चेत् आख्याते नाम तिङन्तस्थले अपि एवमेव वक्तुं शक्यते गम्यमानक्रियया कर्तुः योगः, तथा सति तत्रापि भावनायाः वाच्यत्व असिद्धिः। सो भावना तत्रापि वाच्या न स्यात्, भावनायाः वाच्यत्वं तु मीमांसकैः इष्यते। एवञ्च भिन्नेषु कारकार्थेषु प्रत्ययाः विधीयन्ते, ते च प्रत्ययाः क्रियां विना न सम्भवन्ति, अतः क्रिया भवेत्, सा च क्रिया धातुना वाच्या इति वैयाकरणानां वादः। So it will continue and we will read that in the next class. Any questions? Or else we can read the Karika. फणिभाषितभाष्याब्धे शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते। फलव्यापारयोर्धातुराश्रयेतु तिङस्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणम्। फलव्यापारयोस्तत्र फले तङ्यक्चिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम्। उत्सर्गोऽयं कर्मकर्तृविषयादौ विपर्ययात् तस्मात् यथोचितं ज्ञेयं द्योतकत्वं यथागमम्। व्यापारो भावना सैवोत्पादना सैव च क्रिया कृण्यो कर्मकतापत्तेर्न हि यत्नोऽर्थ इष्यते। किन्तु उत्पादनमेवातः कर्मवत्स्याद्यगाद्यपि कर्मकर्तर्यन्यथा तु न भवेत्तदृशेरिव। निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः। तस्मात् करोतिर्धातोः स्याद्व्याख्यानन्नत्वसौ तिङां पक्ववान् कृतवान् पाकं किङ्कृतं पक्वमित्यपि। किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि किञ्च क्रियावाचकतां विना धातुत्वमेव न। सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत् पाठमात्रेण युक्तमित्याकरे स्फुटम्। धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं च क्रियार्थता अन्योन्यसंशयस्पष्टस्तस्मादस्तु यथाकरम्। अस्त्यादावपि धर्म्यंशे भाव्येऽस्त्येव हि भावना अन्यत्राशेषभावात्तु सा तथा न प्रकाशते। फलव्यापारयोरेकनिष्ठतायामकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः। आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे सघन्यादिष्वपि क्रमः। साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना सिद्धभावस्तु यस्तस्याः सघन्यादिनिबन्धनः। संबोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः धातुसम्बन्धाधिकारनिष्पन्नमसमस्तनन्य तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम्। यदि पक्षेऽपि वत्यर्थः कारकं जनन्यादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना। अविग्रहागतादिस्था यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत्कृतपूर्व्यादिषु स्थिता। कृत्वोऽर्थाः तु मुन्वत्स्युरिति चेत् सन्ति क्वचित् अतिप्रसङ्गो नोद्भाव्योऽभिधानस्य समाश्रयात्। भेद्यभेदकसम्बन्धोपाधिभेदनिबन्धनम् साधुत्वं तदभावेऽपि बोधो नेह निवार्यते। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। धन्यवादाः. So the next class is on Thursday, same time.